श्री सरस्वती पंचकम। ॐ सुरमकुंच मध्यागो मरला मध्य शोभितो नदीतट प्रतिष्ठतः स्थिर प्रशांत लोचनः हृदस्वरात्मिका स्मरन् मनयो यशस्वतिनं सरस्वतिस्तवं पठं कदा यतिर्भवाभ्यहम्। ॐ लसस्थिताम्बुरुहवर्णा वस्त्राभासिता स्तुतिं स्फुरद्विभूषणाश्रया विलासिनां मञ्जरीं त्रिलोकश्रेष्ठसुन्दरी कथा कलापवल्लरीं सरस्वतीस्तवं पठं कदा यतिर्भवाम्यहम्। कवित्वकीर्ति बुद्धिवृद्धि शास्त्रज्ञानदास्तुतिं समीक्ष शोचत के तत्त्वदायिनामं जरिं त्रिलोकवेद्यतत्त्वज्ञानदाविचारवल्लरीं सरस्वतीस्तवं पठं कदा यतिर्भवाम्यहम्। प्रकृष्टपाठशालाया सुगेयगीतमालया परमात्मवेदभाषाया नितान्तब्रह्मा विद्याया असंख्ययोगयोगिना प्रतिष्ठिता शिवास्तवं सरस्वतीस्तवं पठकन्दा यतिर्भवाम्यहम्। निशम्य कर्मसंभव प्रपुण्य पापयुग्मकं विनश्य गोसमूह जातन स्वारार्थ संस्रुतिं निपत्य देह गर्व सर्व मान पुंज दुर्मतिं सरस्वतीस्तवं पठकन्दा यतिर्भवाम्यहम्। सरस्वतीस्तवं पठकन्दा यतिर्भवाम्यहम्। सरस्वतीस्तवं पठकन्दा यतिर्भवाम्यहम्। श्री सरस्वती पंचकम। ॐ सुरमकुंच मध्यागो मरला मध्य शोभितो नदीतट प्रतिष्ठतः स्थिर प्रशांत लोचनः हृदस्वरात्मिका स्मरन् मनयो यशस्वतिनं सरस्वतीस्तवं पठं कदा यतिर्भवाभ्यहम्। ॐ लसस्थिताम्बुरुहवर्णा वस्त्राभासिता स्तुतिं स्फुरद्विभूषणाश्रया विलासिनां मञ्जरीं त्रिलोकश्रेष्ठसुन्दरी कथा कलापवल्लरीं। सरस्वतीस्तवं पठं कदा यतिर्भवाम्यहम्। कवित्वकीर्ति बुद्धिवृद्धि शास्त्रज्ञानदास्तुतिं समीक्ष शोचत के तत्त्वदायिनामं जरिम्। त्रिलोकवेद्यतत्त्वज्ञानदाविचारवल्लरीं सरस्वतीस्तवं पठं कदा यतिर्भवाम्यहम्। प्रकृष्टपाठशालाया सुगेयगीतमालया परमात्मवेदभाषाया नितान्तब्रह्मा विद्याया असंख्ययोगयोगिना प्रतिष्ठिता शिवास्तवं सरस्वतीस्तवं पठकन्दा यतिर्भवाम्यहम्। निशम्य कर्मसम्भव प्रपुण्य पापयुग्मकं विनश्य गोसमूह जातन स्वारार्थ संस्रुतिं निपत्य देह गर्व सर्व मान पुञ्ज दुर्मतिं सरस्वतीस्तवं पठकन्दा यतिर्भवाम्यहम्। सरस्वतीस्तवं पठकन्दा यतिर्भवाम्यहम्। सरस्वतीस्तवं पठकन्दा यतिर्भवाम्यहम्। श्री सरस्वती पंचकम। ॐ सुरमकुञ्च मध्यागो मरला मध्यशोभितो नदीतटप्रतिष्ठतः स्थिरप्रशान्तलोचनः हृदस्वरात्मिका स्मरन्मनयो यशस्वतीनं सरस्वतीस्तवं पठं कदा यतिर्भवाभ्यहम्। ॐ लसस्थिताम्बुरुहवर्णा वस्त्राभासितास्तुतिं स्फुरद्विभूषणाश्रया विलासिनां मञ्जरीं त्रिलोकश्रेष्ठसुन्दरी कथा कलापवल्लरीं सरस्वतीस्तवं पठं कदा यतिर्भवाम्यहम्। कवित्वकीर्ति बुद्धिवृद्धि शास्त्रज्ञानदास्तुतिं समीक्ष शोचत के तत्त्वदायिनामं जरिम्। त्रिलोकवेद्यतत्त्वज्ञानदाविचारवल्लरीं सरस्वतीस्तवं पठं कदा यतिर्भवाम्यहम्। प्रकृष्टपाठशालाया सुगेयगीतमालया परमात्मवेदभाषाया नितान्तब्रह्मा विद्याया असंख्ययोगयोगिना प्रतिष्ठिता शिवास्तवं सरस्वतीस्तवं पठकन्दा यतिर्भवाम्यहम्। निशम्य कर्मसम्भव प्रपुण्य पापयुग्मकं विनश्य गोसमूह जातन स्वारार्थ संस्कृतिं निपत्य देह गर्व सर्व मान पुञ्ज दुर्मतिं सरस्वतीस्तवं पठकन्दा यतिर्भवाम्यहम्। सरस्वतीस्तवं पठकन्दा यतिर्भवाम्यहम्। सरस्वतीस्तवं पठकन्दा यतिर्भवाम्यहम्। श्री सरस्वती पंचकम। ॐ सुरमकुञ्च मध्यागो मरला मध्यशोभितो नदीतटप्रतिष्ठतः स्थिरप्रशान्तलोचनः हृदस्वरात्मिका स्मरन्मनयो यशस्वतीनं सरस्वतीस्तवं पठं कदा यतिर्भवाभ्यहम्। ॐ लसस्थिताम्बुरुहवर्णा वस्त्राभासितास्तुतिं स्फुरद्विभूषणाश्रया विलासिनां मञ्जरीं त्रिलोकश्रेष्ठसुन्दरी कथा कलापवल्लरीं सरस्वतीस्तवं पठं कदा यतिर्भवाम्यहम्। कवित्वकीर्ति बुद्धिवृद्धि शास्त्रज्ञानदास्तुतिं समीक्ष शोचत केतत्वदायिनामं जरिं त्रिलोकवेद्यतत्त्वज्ञानदाविचारवल्लरीं सरस्वतीस्तवं पठं कदा यतिर्भवाम्यहम्। प्रकृष्टपाठशालाया सुगेयगीतमालया परमात्मवेदभाषाया नितान्तब्रह्मा विद्याया असंख्ययोगयोगिना प्रतिष्ठिता शिवास्तवं सरस्वतीस्तवं पठकन्दा यतिर्भवाम्यहम्। निशम्य कर्मसम्भव प्रपुण्य पापयुग्मकं विनश्य गोसमूह जातन स्वारार्थ संस्कृतिं।